अथ प्रभावपद्धतिः तृतीया श्रीमान्वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नता उन्नतानामवनतिः नतानां यत्र चोन्नतिः वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिः नतानां यत्र चोन्नतिः निःशेषमम्बरतलं यदि पत्रिका स्यात् र्णवी यदि समेत्यमशी भवित्री भक्तसहस्रवदनः पुरुषः स्वयं चेत् लिख्येतरङ्गपतिपादुकयोः प्रभावः वेदोपबृंहणकुतूहलिना निबद्धं विश्वं भरश्रुतिभवे न महर्षिणा यत् व्यासेन यच्च मधुसूदनपादरक्षे वे चक्षुषी त्वदनुभावमवेक्षितुं नः प्रत्यक्षयन्ति परिशुद्धधियो यथावत् रामायणे रघुपुरन्दरपादरक्षे शश्वत्प्रपञ्चितमिदं परयैव वृत्या सङ्क्षेपविस्तरदशासु तवानुभावम् अल्पश्रुतैरपि जनैरनुमीयसे त्वम् रङ्गेशपदुनियतं निगमोपगीता सारं तदर्थमुपबृंहयितुं प्रणीतम् रामायणं तव महिं नियतः प्रमाणम् तिष्ठन्तु श्रुतयस्ततोऽपि महितं जागर्ति तत्पादुके तत्तादृक्प्रथनाय तावकगुणग्रामाय रामायणम् यस्यासीदरविन्दसम्भववधू मञ्जीरशिञ्जरवस्पर्धादुर्धरपादबद्धपणितिर्वल्मीकजन्मा कविः भक्तिप्रह्वपुरप्रभञ्जनजटा वाटी परिमळस्त्याने रङ्गक्षोणिभृदङ्घ्रिपद्मयुगी पूर्णप्रपत्तेः फलम् निश्चिन्वन्ति विपश्चितः शमधना नित्यञ्यदुक्तं सनम् मातर्माधवपादुके तव गुणान् तुमस्तो कधीः कोटीरेषु यदर्पणप्रणयिनाम् सेवाक्षणे स्वर्गिणाम् अन्योन्यं क्षिपतामहं प्रथमिकाः सम्मर्दकोलाहलम् विश्वक्सेन विहारवेत्रलतिका पश्चिराल् लुम्पति योषिद्भूतदृशन्त्यपोढशकटस्थेमानि वैमानि कस्रो तस्मिन् युपलम्भनानि भसितोदञ्चत्परीक्षिन्ति च दूत्यादिष्वपि दुर्वचानिपदयोः कृत्यानि मत्त्वेव यत् धत्ते तत्प्रणयं तदेबचरणं वन्दे तन्मधुकैटभारिपदयोर्मित्रं पदत्रद्वयं यत्तद्भक्तिभरनते न शिरसा यत्र क्वचिद् बिभ्रति द्वित्रब्रह्मविनाडिकावधिपदव्यप्त्या स शङ्कभरत्रासोत्कम्पदशाविषं स्थूलधृतिस्त्रैविष्टपानां गणः पद्माकान्तपदान्तरङ्गविभवद्रिक्तं पदत्रं भजे यद्भक्त्या नमतां त्रिविष्टपसतां चूडापदेष्वर्पितम् नित्यापीतनखेन्दुदिधितिसुधासन्दोहमुच्चैर्वमत्यन्तर्नून ममान्तमन्ति कलसच्छेषा पटच्छद्मना तद्विष्णोः परमं पदत्रयुगणन्त्रय्यन्तपर्यन्तगम् चिन्तातीतविभूतिकं वितरतुः श्रेयांसि भूयान्सिनः यद्विक्रान्तिदशसमुत्थितपदप्रस्यन्ति पाथस्विनीसख्येनेव सदा न तस्यदनुते मौळौ स्थितिं शूलिनः अम्बुन्यम्बुनिधेरनन्यगतिभिर्मीनैः कियद्गम्यते क्लेशेनापि कियद्व्यलङ्घिरभसो तुङ्गैः प्लवङ्गेश्वरैः विज्ञाता कियती पुनः क्षितिभृता मन्थेन गम्भीरता किन्तैः केशवपादुकगुणमहाम् बोधेस्तटस्था वयम् पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अविदितपरिपाकं चन्द्रमुक्तं स यन्ते परिणतभुवनं भुवनं तत्पद्ममभ्यासते वा सकृदपि किल मूर्ध्ना शार्ङ्गिणः पादुके मनुजमनुवहन्तं देहबन्धव्यपाये उपचरति यथार्हं देववर्गस्त्वदीयः स तु नियमितभृत्यः जोषमास्ते कृतान्तः पदसरसि जमेतत्पादुके रङ्गभर्तुः प्रतिनिधिपदवीं ते गाहते स्वेन भूम्ना तदिदमपरधा चेत् तिष्ठतस्तस्य नित्यम् कथमिव विदितार्थास्त्वां भजन्ते महान्तः श्रुतिशिरसि निगूढं कर्मणाञ्चोदितानां त्वदवधिविनिवेशं नाधिगन्तुं क्षमाणां परिहसति मुरारेः पादुके बालिशानाम् पशुवधपरिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमर्घ्यं दैत्यजित्पादरक्षे नमति महति देवे नाकसिन्धोर्विशीर्णाः मुहुरहिपतिचूडा मौळिरत्नभिघातात् परिणतलघिमानः पाथसा मूर्मयस्ते पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः मनसि मुनिजनानां मौळिदेशे श्रुतीनां वचसि च सुकवीनां वर्तसे नित्यमेका तदिदमवगतन्ते शाश्वतं वैश्वरूप्यं परिसरविनतानां मूर्ध्नि दुर्वर्णपङ्क्तिं परिणमयसि शौरेः पादुके त्वं सुवर्णं कुहकजनविदूरे सत्पथे लब्धवृत्तेः क्व खलु विदितस्ते को प्यसौ धातुवादः बलिमथनविहाराद्वर्धमानस्य विष्णोः अखिलमतिपदद्भिर्विक्रमैरप्रमेयः अवधिमनधिगच्छन् पापराशिर्मदीयः समजनिपदरक्षे सावधिस्त्वन्महिम्ना तटभुवि यमुनायास्तुषी यन्निवेशात् वहति निगमशाखा वैभवं नीपशाखा पदकमलमिदं तत् पादुके रङ्गभर्तुः त्वयि भजति विभूतिं पश्य शाखानुशाखा शिरसि विनिहितायां भक्तिनम्रे भवत्यां सपदि तनुभृतस्ताम् उन्नतिं प्राप्नुवन्ति मधुरिपुपदरक्षे यद्वशेनैव तेषाम् अनितरसुलभं तद्धमहस्तापचेयम् सकृदपि भुवनेऽस्मिन्शार्ङ्गिणः पदुके त्वाम् उपनिषदनुकल्पैरुत्तमाङ्गैर्दधानाः नरकमिव महान्तो नाकमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणाम् शमदमगुणदान्तो दन्तवैदेशिकानां शरणमशरणानां शारना मादृशां माधवस्य पदकमलमिदन्ते पादुके रक्ष्यमासीत् अनुदयनिधनानामागमानां निधानं परिचितपदपद्मां पादुके रङ्गिणस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देविमन्दरमाल्यं निगमपरिमलैस्ते वासयन्तीव देवाः कनकसरिदनूपे कल्पवृक्षस्य भूष्णोः लग्ना पादुके मञ्जरी त्वं परिणतिमधुराणां या फलानां सवित्री बहसि निगमवृन्दैः सम्पदं षट्पदानां परिकलयसि चेन्माम् पद्मवासा पादकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनमस्मादृशानाम् अघटितघटनीते शक्तिराविष्कृता स्यात् श्रुतिशतशिरश्च चूडापीडे निपीडयितुं क्षमे दुरितसरितामोघानेता नमोघविसर्पिणः क्रमपरिणमद्वेधश्रेणीशिखा मणिघट्टला मसृणिततले रङ्गक्षोणीभृतो मणिपादुके जगज्जनरक्षणक्षपणसङ्गिनो रङ्गिणः पवित्रतममाद्रिये भगवतः पदत्रद्वयं। शिवत्वकरणक्षमत्रिदिवसिन्धुसम्बन्धिनम् प्रधाव्यचरणम् निजं प्रणिदधाति यत्र प्रभुः यदध्वरभुजां शिरःपदयुगञ्चरङ्गेषितुः दृढं घटयितुम् क्षमम् भवति शेषशेषित्वतः शिरस्त्रमिदमस्तु मे दुरितसिन्धुमुष्टिम् धयम् कदध्वविहति किमपि तत्पदत्रद्वयम् समुत्क्षिपति चेतसि स्थिरनिवेशिता तबकी मुकुन्दमणिपादुके मुहुरुपासनावासना उदर्कपरिकर्कशान् उपरि पर्वणाखर्वितान् अनर्थशतगर्भितान् अमरशं भयी बिभ्रमान् मिगाहं ते रङ्गक्षितिपतिपदत्रायिणि सकृद्वहन्तस्त्वामं तर्विनिहितकुचे लव्यतिकराः मदोद्दामस्तम्बे रमकरटनिर्यन्मधुझरी तरीबाह ेङ् खद्भ्रमरमुखरामङ्गणभुवम् अधिदैवतमापतत्सुकल्पेष्वधिकारं भजतां पितामहानाम् अभिरक्षतु रङ्गभर्तुरेषा करुणाकाचन पादुकामयीनः ध्रुवमिन्द्रियनागशृङ्खला वा निरयद्वारनिवारणार्गळा वा अनपायपदाधिरोहिणी वा मम रङ्गेशविहारपादुके त्वं श्रुतिसीमन्तपदप्रसाधनार्हाम् अधिरङ्गमुपा स्महे मुरारेः महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः बतिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषां मधुवैरिपरिग्रहेषु नित्यं क्षमया त्वं मणिपादुके समेता तदपि क्षमसेन किं परेषाम् त्रिदशादीश्वरशेखरे निवेशं द्वितयं प्रतियन्तिरङ्गभर्तुः कतिचित्काञ्चनपादुके शरण्यम् अभयान्वितमग्रिमं करं वा भवतीशेखरितं भुजं वा भरताश्वसनेषु पादशब्दं वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वं नियतं मकुटेषु निविश्य पदमेव प्रतिपद्यरङ्गभर्तुः परिरक्षसि पादुके पदं त्वं वनुभिद्येतगरीयसां प्रभावः जगतामभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नम् चरणद्वन्द्वमवैमि रङ्गभर्तुः पदरक्षणिवत्सलानिकामम् रघुवीरस्य पदाम्बुजादपि त्वं यदसौ भरतस्त्वयां शवत्वाद् न पुनस्तदृशमन्वभूद्वियोगम् अभिगम्यमुकुन्दपादुके त्वाम् अमति अपनीतातपवारणैः शिरोभिः हरितां पतयो दुरापमन्यैः अनघ्च यमवाप्नुवन्ति भोगम् अपहायसितासितानुपायान् अरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत् धारणभोगसाभिलाषाः प्रणमन्ति ययिमे ययिमेरङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् तव केशवपादुके प्रभावः मम दुष्कर्मचनन् वनं तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रतीमः अस्त्रभूषणतयैव केवलं विश्वमेतदखिलं बिभर्ति यः क्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपातसहधर्मचारिणीं पादुके, पादुके निखिलपातकच्छिदं त्वामशेष जगतामधीश्वरीं भावयामि भरतधिदेवताम् चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपद्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वाम् त्वयैव नित्यं मणिपादरक्षे राजन्वती सृष्टिरियं प्रजानाम् स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्यसे नाथ विशेषणेन बिभर्षि नित्यं मणिपादुके त्वं भूम्ना भक्तैरजस्रं भवतीं दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारां मणिपादुके त्वाम् उत्तं सयन्ति स्वयमुत्तमाङ्गैः शेषासमं शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधरिणि त्वां मोहादनुत्तं सयतां जनानां मूर्ध्नि स्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णा वलयस्तदीयाः भूमिश्रुतीनां भुवनस्य धात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयं पालयितुं क्षमानः सर्वं सः वनित्वं स्थैर्यं कुलक्षोणिभृतां विधत्से शेषादयस्त्वां शिरसा वहन्ती पदप्रसूता परमस्य पुंसः पृथ्वीमहिम्ना मणिपादुके त्वं दैत्यधिपानां बलिनां किरीटा निक्षेपणं ते यदिनाभ्यनन्दन् रङ्गेशपादाबनिरङ्गधाम्नः सोपानतां प्राप्यवहन्त्यमी त्वां मणिपादपीठी त्वं चेति विश्वमान्याः तुल्याधिकार यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योमसदां पदानि त्वय्यायतं यदिदन्न चित्रम् पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनित्वम् शरण्यतायस्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्मा कमलासनाद्यैः अङ्गेषु रङ्गधिपते श्रितेषु पदावनित्वामधिगम्यजातं पदम् मुरारेरधिदैव तन्नः क्षणं सरोजे क्षणपादुके यः कृतातरः किंकुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रं भ्रू किङ्करास्तस्य पुरं वहन्ति ये माधवपादुके त्वाम् पुष्यन्तयेते दिवि निर्विघाताः हंसेन नित्यं शरदप्रभासा कैलासगौरेण ककुद्मता वा रुद्रं श्रितो देवगणः स रुद्रः पद्मासनं सोऽपि च पद्मनाभं सत् त्वामनन्तो न पुनस्त्वमन्यं कयेशपादबनिते प्रभावः परस्य धां नः प्रतिपादनार्हां वदन्ति विद्यां मणिपादुके त्वां यतस्तवैवाधिगमे प्रजानां दूरीभवत्युक् तरपूर्वमहः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वम् वासस्तदीयो मणिपादरक्षे लक्ष्म्याळकामप्यधरीकरोति पदेन विष्णोः किमुते तरेषाम् विसृज्यसङ्गं समुपासते त्वां करोषितान् किं त्वमपेतकामान् कालेन पादावनि सत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप् तपदं प्रभावात् त्यागामिकं निधानं मूर्ध्नादधानां मणिपादुके त्वाम् उत्तंसितं वा पुरुषं भवत्या वदन्ति केचिद् वयमामनः मेव साक्षादधिद्वैव तन्नः मूर्ध्ना सतमधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीं मूर्ध्ना सतमधस्तात् उपरि च विष्णोः पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रभावपद्धतिः तृतीया कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः